श्री परमात्मने नमः। अथ त्रयोदशोऽध्यायः। क्षेत्र विभाग योगः। श्री भगवानुवाच इदं शरीरं कौन्तेय क्षेत्रमित्यभिधीयते वेदत्यो वेति तं प्राहुः क्षेत्रज्ञ इति तद्वितः। क्षेत्रज्ञ सर्वक्षेत्रेषु भारत क्षेत्रज्ञयोर्ज्ञानं यत्तज्ज्ञानं मदं ममः। तच्चेत्रयच्च यादृक् च यद्विकारि यदश्च यत् स च यो यत्प्रभावश्च तत्समासेन मे शृणु। ऋषिभिर्बहुधा गीतम् छन्दोभिर्विविधैः पृथक् ब्रह्मसूत्रपदैश्चैव हेतुमद्भिर्विनिश्चितैः महाबोधान्यहङ्कारः बुद्धिरव्यक्तमेव च इन्द्रियाणि दशैकं च पञ्चचेन्द्रियगोचराः इच्छा द्वेष सुखं दुःखं सङ्घातश्चेदना त्रिभिः वेदक्षेत्रं समासेन सविकारमुदाहृतम् अमानित्वमदम्बित्वम् अहिंसा चान्दिरार्जवम् आचार्योपासनं शौचं स्थैर्यमात्मविनिग्रहः इन्द्रियार्थेषु वैराग्यम् अहङ्कार एव च जन्म मृत्युजरा व्याधि दुःखदोषाणुदर्शनम् अविष्वङ्गः पुत्रधा गृहादिषु नित्यं च समचित्तत्वम् इष्टानिष्टो भवत्तिषु मयि चानन्ययोगेन भक्तिरव्यभिचारिणी विविक्तदेशसेवित्वम् अवधिर्जनसंसदिः अध्यात्मज्ञाननित्यत्वम् तत्त्वज्ञानार्थदर्शनम् वेदज्ञानमिति प्रोक्तम् अज्ञानै यदतोऽन्यथा ज्ञेयै यत्तत् प्रवक्ष्यामि यज्ञत्वामृतमश्नुते अनादिमत्परं ब्रह्म न सत्नासदुच्यते सर्वतः पाणिपादं तत् सर्वदोक्षिशिरोमुखं सर्वतः श्रुतिमल्लोके सर्वमावृत्य तिष्ठति सर्वेन्द्रियगुणापासं सर्वेन्द्रियविवर्जितम् असक्तं सर्वभृच्चैव निर्गुणं गुणभोक्तृ च बहिरन्तश्च भूतानाम् अचरञ्चरमेव च सूक्ष्मत्वर्ततस्तिज्ञेयम् दूरस्थञ्चान्दिके च तत् अभिक्तं च भूतेषु विभक्तमिव च स्थितम् भूतभर्तृ च तज्ज्ञेयम् वसिष्णुः प्रभविष्णु च ज्योतिषामवितज्ज्योतिः तमसः परमुच्यते ज्ञानं ज्ञेयं ज्ञानगम्यं हृदि सर्वस्य विष्टितम् हृदि क्षेत्रं तदा ज्ञानं ज्ञेयं चोक्तं समासतः मद्भक्त येदविज्ञाय मद्भावयोपपद्यते प्रकृतिं पुरुषं चैव उपावपि विकारांश गुणांश्चैव विद्धि प्रकृतिसम्भवान् कार्यकारणकर्तृत्वे हेतुप्रकृतिरुच्यते पुरुषः सुखदुःखानां भोक्तृत्वे हेतुरुच्यते पुरुषः प्रकृतिस्थो हि भुङ्क्ते प्रकृतिजान् गुणान् कारणं गुणसङ्कोऽस्य सदसत्यो निजन्मसु उपद्रष्टानुमत्ता च भर्ता भोक्ता महेश्वरः परमात्मेति चाप्युक्तः देहेऽस्मिन् पुरुषः परः य एव वेत्ति पुरुषं प्रकृतिं च गुणैः सह सर्वदा वर्तमानोऽपि स भूयोऽभिजायते ध्यानेनात्मनि पश्यन्ति केचिदात्मानमात्मना अन्ये साङ्ख्येन योगेन
कर्मयोगेन चापरे अन्ये त्वेवमजानन्तः श्रुत्वान्येभ्य उभाषते तेऽपि साधितरन्त्येव मृत्युं श्रुतिपरायणाः यावत् सञ्जायते किञ्चित् सत्त्वं स्थावरजङ्गमम् क्षेत्रक्षेत्रज्ञसंयोगात् तद्विद्धि भरतर्षभ समं सर्वेषु भूतेषु तिष्ठन्तं परमेश्वरं विनाश्यन्तं यः पश्यति स पश्यति समं पश्यन् हि सर्वत्र समवस्थितमीश्वरं न हीनस्त्यात्मात्मनाम् आत्मानं ततो याति परां गतिं प्रकृत्यैव च कर्माणि क्रियमाणानि सर्वशः यः पश्यति तदात्मानम् अकर्तारं स पश्यति यथा भूतभृतक् भावम् एकस्तमनुपश्यति तत एव च विस्तारं ब्रह्म सम्पद्यते तदा अनादित्वान् निर्गुणत्वात् परमात्मायमव्ययः शरीरस्थोऽपि कौन्तेय न करोति न लिप्यते यदा सर्वगतं सौक्ष्म्यात् आकाशन्नोपलिप्यते सर्वत्रावस्थितो देहे तदात्मानोपलिप्यते यथा प्रकाशयत्येकः कृष्णल्लोकमिमं रविः क्षेत्रं क्षेत्री तदा कृष्णं प्रकाशयति भारत क्षेत्रक्षेत्रज्ञोरेवम् अन्तरं ज्ञानचक्षुषा भूतप्रकृतिमोक्षं च ये विदुर्यान्ति ते परम् ॐ तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्याया योगशास्त्रे श्रीकृष्णार्जुन संवादे क्षेत्रक्षेत्रज्ञविभागयोगो नाम त्रयोदशोऽध्यायः। ॐ श्री परमात्मने नमः। अथ चतुर्दशोऽध्यायः गुणत्रयविभागयोगः। श्रीभगवानुवाच परं भूय प्रवक्ष्यामि ज्ञानानाज्ञानमुत्तमम् ज्ञात्वा मुनयः सर्वे परां सिद्धिमिदो गताः इदं ज्ञानमुपाश्रित्य न साधर्म्यमागताः सर्गे दीनोपजायन्ते प्रलये न व्यतन्ति च मम यो निर्महद् ब्रह्म तस्मिन् गर्भं ददाम्यहं सम्भवः सर्वभूतानां ततो भवति भारत सर्वयोनिषु कौन्तेय मूर्तयः सम्भवन्ति याः तासां ब्रह्म महद्योनिः अहं बीजप्रदः पिता सत्त्वं रजस्तम इति गुणाः प्रकृतिसम्भवाः निबध्नन्ति महाबाहो देहे देहिनमव्ययम् तत्र सत्त्वं निर्मलत्वात् प्रकाशकमनामयम् सुखसङ्गेन बध्नाति ज्ञानसङ्गेन चानक रजो रागात्मकौ विद्धि तृष्णासङ्गसमुद्भवम् तन्निबध्नाति कौन्तेय कर्मसङ्गेन देहिनम् तमस्त्वज्ञानजौ विद्धि मोहनं सर्वदेहिनां प्रमादालस्य निद्राभिः तन्निबध्नाति भारत सत्त्वं सुखे सञ्चयति रजः कर्मणि भारत ज्ञानमावृत्य तुत्तमः समाधे सञ्जयत्युत रजस्तमश्चाभिभूयः सत्त्वं भवति भारत रजः सत्त्वं तमश्चैव तमः सत्त्वं रजस्तथा सर्वद्वारेषु देहेऽस्मिन् प्रकाश उपजायते ज्ञानै यदा तदा विद्यात् विवृद्धं सत्त्वमित्युत लोभः प्रवृत्तिरारम्भः कर्मणामसमस्पृहा रजस्येतानि जायन्ते विवृत्ते भरतर्षभ अप्रकाशो प्रवृत्तिश्च प्रमादो मोह एव च
तमस्येतानि जायन्ते विवृत्ते गुरुनन्दन यदा सत्त्वे प्रवृत्ते तु प्रलयैयादिदेहभृत् तथोत्तमविदाल्लोकान् अमलान् प्रतिबध्यते रजसि प्रलयं गत्वा कर्मसङ्गिषु जायते तथा प्रलीनस्तमसि मूढयोनिषु जायते कर्मणः सुहृदस्याहुः सात्विकं निर्मलं फलं रजसस्तु फलं दुःखम् अज्ञानं तमसः फलम् तत्त्ववात् सञ्जायते ज्ञानं रजसो लोभ एव च प्रमादमोहौ तमसः भवदो ज्ञानमेव च ऊर्ध्वं गच्छन्ति सत्त्वस्ताः मध्ये तिष्ठन्ति राजसाः जगन्यगुणवृत्तिस्ताः अधो गच्छन्ति तामसाः नान्यं गुणेभ्यः तथा द्रष्टानुपश्यति गुणेभ्यश्च परौ वेत्ति मद्भावं सोऽधिगच्छति गुणानेतानतीत्यत्रीन् देहि देह समुद्भवान् जन्म मृत्युजरा दुःखैः विमुक्तो मृतमश्नुते अर्जुन उवाच कैर्लिङ्गैः श्रीगुणानेतान् अधीतो भवति प्रभो किमाचारगदं चैदान् श्रीन् गुणान् अधिवर्तते श्रीभगवानुवाच प्रकाशं च प्रवृत्तिं च मोहमेव च पाण्डव न त्वेष्टि सम्प्रवृत्तानि अनुवृत्तानि काङ्क्षति उदासीनवदासीनः मुनयो न विचाल्यते गुणा वर्तन्त इत्येव योऽवतिष्ठति नेङ्गते समदुःखसुखस्वस्थः समलोष्टाश्मकाञ्चनः तुल्यप्रिया प्रियो धीरः तुल्यनिन्दात्मसंस्तुतिः मानापमानयोस्तुल्यः तुल्यो मित्रारिपक्षयोः सर्वारम्भपरित्यागी गुणातीत स उच्यते माञ्चयो व्यभिचारेण भक्तियोगेन सेवते सगुणान् समधित्यैतान् ब्रह्मभूयाय कल्पते ब्रह्मणो हि प्रतिष्ठाहम् अमृतस्याव्ययस्य च शाश्वतस्य च धर्मस्य सुखस्यैकान्तिकस्य च ॐ तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्याया योगशास्त्रे श्रीकृष्णार्जुनसंवादे गुणत्रयविभागयोगो नाम चतुर्दशोऽध्यायः। ॐ श्री परमात्मने नमः। अथ पञ्चदशोऽध्यायः पुरुषोत्तमयोगः। श्रीभगवानुवाच ऊर्ध्वमूलमदः शाखम् अश्वत्थं प्राहुरव्ययं सन्तांसि यस्य पर्णानि यस्तौ वेद स वेदवित् अधश्चोत्त्वं प्रसृतास्तस्य शाखाः गुणप्रवृत्ता विषयप्रबालाः अधश्च मूलाननुसन्ततानि कर्मानुबन्धीनि मनुष्यलोके न रूपमस्येह ततोपलप्यते नान्तो न चादिर्न च सम्प्रतिष्ठाः अश्वत्थमेनं सुविरूढमूलम् अशङ्गशस्त्रेण दृढेन चित्वा ततः पदं तत्पदिमार्गितव्यं यस्मिन् गता न निवर्तन्ति भूयः तमेव चात्यं पुरुषं प्रपद्ये यतः प्रवर्तन्ति प्रसृता पुराणी निर्माणमोहोजितशङ्कदोषाः अध्यात्मनित्या विनिवृत्तकामाः तन्त्रैर्विमुक्ताः सुखदुःखसंज्ञैः गच्छन्त्यमूढाः पदमव्ययं तत् न तत्पायसे सूर्यः न शशाङ्को न पावकः यत्गत्वा न निवर्तन्ते यत्ताम परमं ममैवांसो जीवलोके जीवभूतः सनातनः मनःषष्ठान्द्रियाणि प्रकृतिस्थानि कर्षति
शरीरै यदवाप्नोति यच्चाप्युत्क्रामतीश्वरः गृहीत्वैतानि सय्यानि वायुर्गन्धानि वाशयात् श्रोत्रं चक्षुस्पर्शनं च रसनं घ्राणमेव च अधिष्ठाय मनश्चायं विषयानुपसेवते उत्क्रामन्दं स्थितौ वापि विज्ञानौ वा गुणान्वितं विमूढानानुपश्यन्ति पश्यन्ति ज्ञानचक्षुषः यतन्तो योगिनश्चैनं पश्यन्त्यात्मन्यवस्थितं यदन्तोऽप्यकृतात्मानः नैनं पश्यन्त्यचेतसः यथातिथ्यकथन्ते च जगद्भासयदेखिलं यच्चन्द्रमसि यच्चाग्नौ तत्तेजो विद्धि मामकम् कामविस्य च भूतानि कारयाम्यहमोजसा पुष्णामि सौषधी सर्वाः सोमो भूत्वा रसात्मकः अखौ वैश्वानरो भूत्वा प्राणिनां देहमाश्रितः प्राणापानसमायुक्तः पचाम्यन्तं च दुर्विधम् सर्वस्य चाहं हृदि सन्निविष्टः मत्तः स्मृतिर्ज्ञानमवोहनं च वेदैश्च सर्वैरहमेव वेद्यः वेदान्तकृत्वेन विदेव चाहं द्वाविमौ पुरुषौ लोके क्षरं चाक्षर एव च क्षरः सर्वाणि भूतानि गूढस्थोऽक्षर उच्यते उत्तमः पुरुषस्त्वन्त्यः परमात्मेत्युदाहृतः यो लोकत्रयमाविश्य बिभर्त्यव्यय ईश्वरः यस्माक्षरमधीदोऽहम् अक्षरादपि चोत्तमः अतोऽस्मि लोके वेते च प्रथितः पुरुषोत्तमः यो मामेवमसम्मूढः जानाति पुरुषोत्तमं स सर्वविद् भजति माम् सर्वभावेन भारत इति गुह्यतमं शास्त्रम् इदमुक्तं मया नकः एतत् बुद्ध्वा बुद्धिमान् स्यात् कृतकृत्यश्च भारत ॐ तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्याया योगशास्त्रे श्रीकृष्णार्जुनसंवादे पुरुषोत्तमयोगो नाम पञ्चदशोऽध्यायः। ओम श्री परमात्मने नमः। अथ षोडशोऽध्यायः दैवासुरसम्पद्विभागयोगः। श्रीभगवानुवाच अभयं सत्त्वसंशुद्धिः अज्ञानयोगव्यवस्थितिः दानं तमश्च यज्ञश्च स्वाध्यायस्तप आर्जवम् अहिंसा सत्यमक्रोधः त्यागः शान्तिरभैषुणम् दया भूतेष्वलोलुप्त्वम् आर्दवम् ह्रीरचापलम् देह देह देजः क्षमातृतिः शौचम् अद्रोहो नादिमानिता भवन्ति सम्पदं दैवीं बीजादस्य भारत दम्भो धर्मोऽभिमानश्च क्रोधः पारुष्यमेव च अज्ञानं चाभिजातस्य पार्थसम्पदमासुरीम् दैवी सम्पद्विमोक्षाय निर्बन्धायासुरीमता माचुषः सम्पदं दैवीम् अभिजातोऽसि पाण्डव द्वौ भूतसर्गौ लोकेऽस्मिन् दैव आसुर एव च दैवो विस्तरसः प्रोक्तः आसुरं पार्थ मे शृणु प्रवृत्तिं च निवृत्तिं च धना विदुरासुराः न चौचन्नाभिचाचारः न सत्यं तेषु विद्यते असत्यम् अप्रतिष्ठन्ते जगदाहुरनीश्वरम् अपरस्परसम्भूतं किमन्यत् कामहैतुकम् वेदां दृष्टिमवष्टभ्य नष्टात्मानोऽल्पबुद्धयः कर्माणः क्षयाय जगतो हिताः काममाश्रित्य दुष्पूरं दम्भमानमतान्विताः मोहात् गृहीत्वा सत्ग्राहान् प्रवर्तन्ते शुचिव्रताः
चिन्तामम अपरिमेयां च प्रलयान्तामुपाश्रिताः कामोपभोगपरमाः एतावदिति निश्चिताः आशापाशसदैर्बद्धाः कामक्रोधपरायणाः ईहन्ते कामभोगार्थम् अन्यायेनार्थसञ्चयान् इदमद्य मया लब्धम् इमं प्राप्स्ये मनोरथम् इतमस्तीतमपि मे भविष्यति पुनर्धनम् असौ मया हतः शत्रुः अनिष्ये चापरानपि ईश्वरोऽहमहं भोहि सिद्धोऽहं बलवान् सुखी आद्योऽपि जनवानस्मि ओन्योऽस्ति सदृशो मया यक्ष्ये दास्यामि मोदिष्य विद्यज्ञानविमोहिताः अनेकचित्तविभ्रान्ता मोहजालसमावृताः प्रसक्ता कामभोगेषु पतन्ति नरकेषु च आत्मसम्भावितौ स्तप्ताः धनमानमतान्विताः यजन्ते नाम यज्ञैस्ते दम्भेनाविधिपूर्वकम् अहङ्कारं फलं दर्भं कामं क्रोधं च संश्रिताः माम् आत्मपरदेहेषु परत्विषन्दोऽप्यसूयकाः तानहं द्विषदः क्रूरान् संसारेषु नराधमान् किं शुभाम्यजस्रमाशुभान् आसुरीष्वेव योनिषु आसुरीं योनिमापन्नाः मूढा जन्मनि जन्मनि मामप्राप्यैव कौन्तेय ततो यान्त्यधमां गतिम् त्रिविधं नरकस्येदम् घारं नाशनमात्मनः कामः क्रोधस्तदा लोभः तस्मादेतत्त्रयं न्यजेत् वेदैर्विमुक्तः कौन्तेय तमोद्वारैस्त्रिभिर्नरः आचरत्यात्मनः श्रेयः ततो याति परां गतिम् यशास्त्रविधिमुत्सृज्य वर्तते कामकारतः न स सिद्धिमवाप्नोति न सुखं न परां गतिम् तस्मात् शास्त्रं प्रमाणन्ते कार्यकार्यव्यवस्थितौ ज्ञात्वा शास्त्रविधानोक्तं कर्म कर्तुमिहार्हसि ॐ तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्याया योगशास्त्रे श्रीकृष्णार्जुनसंवादे दैवासुरसम्पद्विभागयोगो नाम षोडशोऽध्यायः। ॐ श्रीपरमात्मने नमः। अथ सप्तदशोऽध्यायः श्रद्धात्रयविभागयोगः। अर्जुन उवाच ये शास्त्रविधिमुत्सृज्य भजन्ते श्रद्धयान्विताः तेषां निष्ठा कृष्ण सत्त्वमाहो रजस्तमः। श्रीभगवानुवाच त्रिविधा भवति श्रद्धा देहिनां सा स्वभावजा सात्विकी राजसी चैव तामसी चेति तां शृणु सद्भानुरूपा सर्वस्य श्रद्धा भवति भारत श्रद्धामयोऽयं पुरुषः यो यच्छ्रद्धः स एव सः यजन्ते सात्विका देवान् यक्षरक्षांसि राजसाः प्रेधान् भूतगणाश्चान्ये यजन्ते तामसा जनाः अशास्त्रविहितं घोरं तप्यन्ते ये तपो जनाः दम्भाहङ्कारसंयुक्ताः कामरागफलान्विताः कर्षयन्तः शरीरस्थं भूतग्राममचेतसः मां चैवान्तः शरीरस्थं तान् विद्यासुरनिश्चयान् आहारस्त्वपि सर्वस्य त्रिविधो भवति प्रियः यज्ञस्तपस्तथा दानं तेषां भेदमिमं शृणु।
आयुस्सत्प्रबलारोग्य सुखप्रीतिविवर्धनाः रस्या स्निग्धा स्थिरा हृद्याः आहारा सात्विकप्रियाः कट्वं ललवनात्युष्ण तीक्ष्णरूक्षविदाहिनः आहारराजस्येष्टाः दुःखसोघामयप्रताः यद्यातयामङ्कदरसं भूदिपर्युषितं च यत् उच्छिष्टमपि चामेद्यं भोजनं तामसप्रियम् अबलाकाङ्क्षिभिर्यज्ञः विधिपृष्ठो य युज्यते यष्टव्यमेवेति मनः समाधाय स सात्विकः अभिषन्दाय तु फलं सम्भार्तमपि चैव यत् युज्यते भरतश्रेष्ठ तैर्यज्ञौ विद्धिदाजसं विधिहीन विनिहीनमसृष्टार्णं मन्त्रहीनमदक्षिणं श्रद्धाविरहितै यज्ञं तामसं परिचक्षते देवद्विजगुरुप्राज्ञभोजनं शौचमार्जवम् ब्रह्मचर्यमहिंसा च शारीरन्तप उच्यते अनुद्वेगरौ वाक्यं सत्यं प्रियहितं च यत् स्वाध्यायाभ्यसनं चैव वाङ्मयं तप उच्यते मनः प्रसादः सौम्यत्वं मौनमात्मविनिग्रहः भावसंशुद्धिरित्येतत् तपो मानसमुच्यते श्रद्धया परया तप्तं तपस्तन्त्रिविधं नरैः अपलाकाङ्क्षिभिर्युक्तैः सात्विकं परिचक्षते तत्कारमानभूचार्थं तपोथम्भेन चैव यत् क्रियते तदिह प्रोक्तं राजसञ्चलमध्रुवं मूढग्राहेण मात्मनो यत् पीडया क्रियते तपः परस्योत्सादनार्थौ वा तत्ताममुदाहृतं धातव्यमिति यत्तानं हीयतेऽनुपकारिणे देशे काले च पात्रे च तत्थानं सात्विकं स्मृतं यत्तु प्रत्युपकारार्थं फलमुह्यन्ति पश्यद्वा न पुनः फलमुद्दिश्य वा पुनः दीयते च परिक्लिष्टं तद्धानं राजसंस्मृतम् अदेशकाले यद्धानम् अपात्रेभ्यश्च दीयते असत्कृतमवज्ञातं तत्तामसमुदाहृतम् ॐ तत्सदिति निर्देशः ब्रह्मणस्त्रिविधः स्मृतः ब्रह्माणस्तेन वेदाश्च यज्ञाश्च विहिताः पुरा तस्मादोमित्युदाहृत्य यज्ञदानतपः क्रियाः प्रवर्तन्ते विधानोक्ताः सततं ब्रह्मवादिनां तदिध्यनभिसन्ताय फलैयज्ञतपः क्रियाः दानक्रियाश्च विविधाः क्रियन्ते मोक्षकाङ्क्षिभिः सद्भावे साधुभावे च सिद्ध्येत् तत्प्रयुज्यते प्रशस्ते कर्मणि तदा तच्चप्त पार्थयुज्यते यज्ञे तपसि दाने च स्थितिस्थिति चोच्यते कर्म चैव तत्तदर्थीयं सिद्ध्येवापि दीयते अश्रद्धयाहुदं तत्तं तपस्तं कृतं च यत् असदेत्युच्यते पार्थ न च तत्प्रेत्य नो इह ॐ तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्याया योगशास्त्रे श्रीकृष्णार्जुनसंवादे श्रद्धात्रयविभागयोगो नाम सप्तदशोऽध्यायः। ओम श्री परमात्मने नमः। अथ अष्टादशोऽध्यायः मोक्षसंन्यासयोगः। अर्जुन उवाच संन्यासस्य महाबाहो तत्त्वमिच्छामि वेदितुं त्यागस्य च हृषीकेश पृथक् केशिनिषूदनः। श्रीभगवानुवाच काम्यानां कर्मणां न्यासं संन्यासं कवयो विदुः
सर्वकर्मफलत्यागं प्रागुस्त्यागौ विचक्षणाः त्याज्यं दोषवदित्येके कर्म प्राहुर्मनीषिणः यज्ञदानतपः कर्म न त्याज्यमिति चापरे निश्चयं शृणु मे तत्र रागे भरत सत्तम त्यागो हि पुरुषौ व्याघ्र विविधः सम्प्रति प्रकीर्तितः यज्ञदानतपः कर्म न त्याज्यं कार्यमेव तत् यज्ञो दानं तपश्चैव पावनानि मनीषिणां वेदान्यपि तु कर्माणि सङ्गं त्यक्त्वा फलानि च कर्तव्यानीति मे पार्थ निश्चितं मदमुत्तमं नियतस्तु तु सन्न्यासः कर्मणो नोपपद्यते मोहो तस्य परित्यागः तामसः परिकीर्तितः दुःखमित्येव यत्कर्म कायक्लेशपयोत्यजेत् सकृत्वा राजसं त्यागं नैव त्यागफलं लपेत् कार्यमित्येव यत्कर्म नियतं क्रियतेऽर्जुन सङ्गं त्यक्त्वा फलं चैव सत्यागः सात्विको मतः न तेष्य कुशलं कर्म कुशलेनानुषज्यते त्यागी सत्त्वसमाविष्टः मेधावी छिन्न संशयः न हि देहभृता सत्यं त्यक्तं कर्म अन्यशेषतः यस्तु कर्मफलत्यागी सत्यागीत्यभिधीयते अनिष्टमिष्टं मिश्रं च त्रिविधं कर्मणः फलं भवत्यत्याहिनां प्रेत्य न तु सन्न्यासिनां क्वचित् पञ्चैतानि महाबाहो कारणानि निपोतमे सांख्ये कृतान्ते प्रोक्तानि सिद्धये सर्वकर्मणाम् अधिष्ठानं तदा कर्ता करणं च पृथक्वितं विदिता च पृथक् चेष्टाः दैवं चैवात्र पञ्चमं शरीरवाङ्मनो वीर्यते कर्म प्रारपते नरः न्यायौ वा विपरीतौ वा पञ्चैते तस्य हेतवः तत्रैवं सदि कर्तारम् आत्मानं केवलं तु यः पश्यत्कृद्बुद्धिवान् न स पश्यति दुर्मतिः यस्य नाहङ्कृतो भावः बुद्धिर्यस्य न लिप्यते हत्वापि स इमान् लोकान् न हन्ति न निपत्यते ज्ञानं ज्ञेयं परिज्ञाता त्रिविधा कर्म चोदना करणं कर्म कर्तेति त्रिविधः कर्म संग्रहः ज्ञानं कर्म च कर्ता च त्रितैव गुणभेदतः प्रोच्यते गुणसङ्ख्याने यथावत् शृणुदान्यपि सर्वभूतेषु येनैकं भावमव्ययमीक्षते अविभक्तौ विभक्तेषु तज्ज्ञानौ विद्धि सात्विकं पृथक्त्वेन तु यज्ञानं नानाभावान् पृथक्विदान् वेति सर्वेषु भूतेषु तज्ज्ञानौ विद्धि राजसं यत्तु कृष्णवते कस्मिन् कार्ये सक्तमहैतुकम् अदत्वार्थवतल्पं च तत्तामसमुदाहृतं नियतं संग्रहितम् अरागद्वेष दहृतम् अपलप्रेप्सुना कर्म यत्तत्सात्विकमुच्यते यत्तु कामेप्सुना कर्म साहङ्कारेण वा पुनः क्रियते बहुलायासं तत्राजसमुदाहृतम् अनुपन्तं क्षयं हिंसान् अनपेक्ष्य च पौरुषं मोहतारप्यते कर्म यत्तत्तामसमुच्यते मुक्तसङ्गो न हौवाति प्रत्युत्साहसमन्वितः सिद्ध्यसिद्ध्योर्निर्विकारः कर्ता सात्विक उच्यते राही कर्मफलप्रेषुः लुब्धो हिंसात्मको शुचिः हर्षशोकान्विदः कर्ता राजसः परिकीर्तितः अयुक्तप्राकृतः
सप्तः षडो नैष्कृतिकोलसः विषादी दीर्घसूत्री च कर्ता तामस उच्यते बुद्धिर्भेदं धृतेश्चैव गुणतस्त्रिविधं शृणु प्रोच्यमाणमशेषेण पृथक्त्वेन धनञ्जय प्रवृत्तिं च निवृत्तिं च कार्याकार्ये भयाभये बन्धं मोक्षं च या वेत्ति सा पार्थ सात्विकी यया धर्ममधर्मं च कार्यं चाकार्यमेव च अयतावत् प्रजानाति बुद्धिः सा पार्थ राजसी अधर्मं धर्ममिति या मन्यते तमसावृता सर्वार्थान् विपरीताश्च बुद्धिः सा पार्थ तामसी धृत्या यया धारयते मनः प्राणेन्द्रियक्रियाः योगेनाव्यभिचारिण्या हृदिः सा पार्थ सात्विकी यया तु धर्मकामार्तान् धृत्या धारयदेऽर्जुन प्रसङ्ख्येन फलाकाङ्क्षी हृदिः सा पार्थ राजसी यया स्वप्नं भयं शोकं विषादं मदमेव च न विमुञ्चति दुर्मेधाः हृदिः सा पार्थ तामसी सुखं त्विदानीं त्रिदितं शृणु मे भरतर्षभ अभ्यासात् रमते यत्र दुःखं तं च निगच्छति यत्तत्करे विषमिव परिणामे मृतोपमम् तत्सुखं सात्विकं प्रोक्तम् आत्मबुद्धिप्रसादजं विषयेन्द्रियसंयोगात् यत्तत् प्रेमृतोपमं परिणामे विषमिव तत्सुखं राजसंस्मृतं यत्प्रे चानुबन्ते च सुखं मोघनमात्मनः निद्रालस्य प्रमादोत्थं तत्तामसमुदाहृतं न ततस्ति पृथिव्या वा विदितेवेषु वा पुनः सत्त्वं प्रकृतिर्जैर्मुक्तं यतेभिः स्यात् त्रिभिर्गुणैः ब्रह्मणक्षत्रियविषां शूद्राणां च परन्तप कर्माणि प्रविभक्तानि स्वभावप्रभवैर्गुणैः तमोतमस्तपः शौचं शान्तिरार्जवमेव च ज्ञानो विज्ञानमास्तिक्यं ब्रह्मकर्म स्वभावजं शौर्यं तेजो त्रिदिर्दाक्ष्यं दानमीश्वरभावश्च क्षात्रं कर्म स्वभावजं कृषिकौ रक्ष्य वाणिज्यं वैश्यकर्म स्वभावजं परिचर्यात्मकं कर्म शूद्रस्याभिस्वभावजं स्वे स्वे कर्मण्यभिरतः संसिद्धिर्लभते नरः स्वकर्मनिरतः सिद्धिं यथा विन्दति तच्छृणु यतः प्रवृत्तिभूतानां येन सर्वमिदं ततं स्वकर्मणा तमप्यर्च्य सिद्धिं विन्दति मानवः श्रेयान् स्वधर्मो विगुणः परधर्मास्वनुष्ठितात् स्वभावनियतं कर्म कुर्वन्नाप्नोति किल्बिषम् सगचं कर्म कौन्तेय सदोषमभिनद्यतेत् सर्वारम्भा हि दोषेण धूमेनाग्निविवावृताः असक्तबुद्धिः सर्वत्र जितात्मा विगतस्पृहः नैष्कर्म्यसिद्धिं परमां संन्यासेनाधिगच्छति सिद्धिं प्राप्तो यदा ब्रह्म तदाप्नोति निबोध मे समासेनैव कौन्तेय निष्ठा ज्ञानस्य या परा बुद्ध्या विशुद्धया युक्तः श्रद्धामानं नियम्य च शब्दादीन् विषयान् त्यक्त्वा रागद्वेषौ व्युतस्य च विविक्तसेवी लक्वासि अथवा खायमानसः ध्यानयोगपरो नित्यं वैराग्यं समुपाश्रितः अहङ्कारं बलं दर्भं कामं क्रोधं परिग्रहं विमुच्य निर्ममः शान्तः ब्रह्मभूयाय कल्पते ब्रह्मभूतप्रसन्नात्मा न शोचति न काङ्क्षति
समः सर्वेषु भूतेषु मद्भक्तिः लभते परां भक्त्या मामभिजानाति यावान् यावान् यच्छामि तत्त्वतः ततो मां तत्त्वतो ज्ञात्वा विशते तदनन्तरं सर्वकर्माण्यभिसता कुर्वाणो मत्यवाश्रयः मत्प्रसाद तव वाप्नोति शाश्वतं पदमव्ययम् चेतसा सर्वकर्माणि मयि सन्न्यस्य मत्परः बुद्धिर्योगमुपाश्रित्य मच्चित्तः सततं भव मच्चित्तः सर्वदुर्गाणि मत्प्रसादात् तरिष्यसि अतच्चेत्त्वमहङ्कारात् न श्रोष्यसि विनङ्क्ष्यसि यदहङ्कारमाश्रित्य नयोच्य इति मन्यसे नित्यैष व्यवसायस्ते प्रकृतिस्त्वां नियोक्ष्यति स्वभावजेन कौन्तेय निबद्धस्वेन कर्मणा कर्तुं नेच्छसि यन्मोहात् हरिष्यस्य वशोऽपि तत् ईश्वरः सर्वभूतानां हृद्देशेऽर्जुन तिष्ठति भ्रामयन् सर्वभूतानि यन्त्रारूढानि मायया तमेव शरणं गच्छ सर्वभावेन भारत तत्प्रसादात् परां शान्तिं तामं प्राप्स्यसि शाश्वतम् इति ते ज्ञानमज्ञातं गुह्यात् गुह्यतरं मया विमृश्यैततः शेषेण यथेच्छसि तदा कुरु सर्वगुह्यतमं भूयः शृणु मे परमवचः इष्टासि मे दृढमिति ततो वक्ष्यामि ते हितं मन्मना भव मद्भक्तः मध्याजी मां नमस्कुरु मामे वैश्यसि सत्यं ते प्रतिज्ञाते प्रियोऽसि मे सर्वधर्मान् परित्यज्य मामेहं शरणं व्रज अहं त्वा सर्वपापेभ्यः मोक्षयिष्यामि मा शुचः इदं ते नातपस्काय मा भक्ताय कदाचन मा सा शुश्रुवे वाच्यं न च मां सोऽप्यसूयति ययितं परमं गुह्यं मद्भक्तेष्वभिधास्यति भक्तिं मयि परां कृत्वा मामे वैश्यत्य संशयः न च तस्मान्ननुष्येषु कच्चिन्मे प्रियकृत्तमः भविता न च मे तस्मात् अन्यः प्रियतरो भुवि आध्येष्यते यच्च इमां धर्म्यं संवादमावयोः ज्ञानयज्ञेन तेनाहं दृष्टस्यामिति मे मतिः श्रद्धावाननसूयश्च शृणुयादपि यो नरः सोऽभिमुक्तः सुभालोकान् प्राप्नुयात् पुण्यकर्मणां कच्चित्तेतच्छ्रुतं पार्थ मयैकाग्रेण चेतसा कच्चिदज्ञानसम्मोहक प्रनष्टस्ते धनञ्जय अर्जुन उवाच नष्टो मोह स्मृतिर्लब्धा तत्प्रसादान्मयाच्युत स्थितोऽस्मि गतसन्देहः करिष्ये वचनं तव सञ्जय उवाच विद्यः वासुदेवस्य पार्थस्य च महात्मनः संवादमिममश्रौषन् अद्भुतं रोमकर्षणं व्यासप्रसादात् श्रुतवान् एतत् गुह्यमहं परं योगैयोगेश्वरात् कृष्णात् साक्षात् कथयतः स्वयं राजन् संस्मृत्य संवादमिममद्भुतं केशवार्जुनयोः पुण्यं हृष्यामि च मुहुर्मुहुः तच्च संसृत्य रूपमत्यद्भुतं हरेः विस्मयो मे महान् राजन् हृष्यामि च पुनः पुनः यत्र योगेश्वरः कृष्णः तत्र पार्थो धनुर्धरः तत्र श्रीर्विजयो भूतिः ध्रुवानेधिर्मदिर्मम ॐ तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्याया योगशास्त्रे श्रीकृष्णार्जुनसंवादे मोक्षसंन्यासयोगो नाम अष्टादशोऽध्यायः। सर्वं कृष्णार्पणम्।